श्री सत्यनारायण स्तोत्रम्। श्री विष्णुं सत्यनारायणं शुद्धभावं समन्वितं व्रतेन तुष्टवां लोके तं नतोऽहं जनार्दनं। पूर्णिमायां यः कुरुते श्रद्धया व्रतमेव च स तुष्यति हृषीकेशः ददाति कामदं फलम्। अन्नदानं यथा श्रेष्ठं सत्यनारायणपूजनं। कृपां कुरु जगन्नाथ भक्तस्य विघ्ननाशिनं। कथाश्रवणसम्पूर्णं पूजनं च विधेयकं सर्वपापविनाशाय पावनं च मनोरथं। सत्यं शिवं सुन्दरं च नारायणं नमोऽस्तुते। व्रतं मे सफलं कुरु सर्वान् कार्यसिद्धये। दीनानाथ दयामूर्ते भक्तवत्सल दयानिधे। पूर्णिमाव्रतं मे त्वं सदा कुरु सुफलप्रदं। नानादोषप्रशमनं सङ्कल्पसिद्धिदायकं सत्यनारायणं देवं नत्वामुच्येत पातकैः। गृहशान्तिकरं नित्यं कलत्रसन्ततिप्रदम्। आरोग्यं यशसः वृद्धिं सर्वं दत्ते जनार्दनः। नरनारीयो सम्यक् पूजये सततं हरिं तेषां न सन्ति विघ्नानि मृत्युप्यपि न दारुणं। व्रतेनानेन भक्त्या च यः स्तौति मधुसूदनं प्राप्नोति मोक्षमाशु च आयुरारोग्यमेव च। स्तोत्रं सत्यनारायणं पूर्णिमायां पठेन्नरः तस्य सर्वं भवेत् सिद्धं। प्रसीदतु जनार्दनः। श्रीविष्णुं सत्यनारायणं शुद्धभावं समन्वितं व्रतेन तुष्टवां लोके तं नतोऽहं जनार्दनं। पूर्णिमायां यः कुरुते श्रद्धया व्रतमेव च स तुष्यति हृषीकेशः ददाति कामदं फलम्। अन्नदानं यथा श्रेष्ठं सत्यनारायणपूजनं। कृपां कुरु जगन्नाथ भक्तस्य विघ्ननाशिनं। कथाश्रवणसम्पूर्णं पूजनं च विधेयकं सर्वपापविनाशाय पावनं च मनोरथं। सत्यं शिवं सुन्दरं च नारायणं नमोऽस्तुते। व्रतं मे सफलं कुरु सर्वान् कार्यसिद्धये। दीनानाथ दयामूर्ते भक्तवत्सल दयानिधे। पूर्णिमाव्रतं मे त्वं सदा कुरु सुफलप्रदं। नानादोषप्रशमनं सङ्कल्पसिद्धिदायकं सत्यनारायणं देवं नत्वामुच्येत पातकैः। गृहशान्तिकरं नित्यं कलत्रसन्ततिप्रदम्। आरोग्यं यशसः वृद्धिं सर्वं दत्ते जनार्दनः। नरनारीयो सम्यक् पूजये सततं हरिं तेषां न सन्ति विघ्नानि मृत्युप्यपि न दारुणं। व्रतेनानेन भक्त्या च यः स्तौति मधुसूदनं प्राप्नोति मोक्षमाशु च आयुरारोग्यमेव च। स्तोत्रं सत्यनारायणं पूर्णिमायां पठेन्नरः तस्य सर्वं भवेत् सिद्धं। प्रसीदतु जनार्दनः। श्रीविष्णुं सत्यनारायणं
शुद्धभावं समन्वितं व्रतेन तुष्टवां लोके तं नतोऽहं जनार्दनं पूर्णिमायां यः कुरुते श्रद्धया व्रतमेव च स तुष्यति हृषीकेशः ददाति कामदं फलम् अन्नदानं यथा श्रेष्ठं सत्यनारायणपूजनं कृपां कुरु जगन्नाथ भक्तस्य विघ्ननाशिनं कथाश्रवणसम्पूर्णं पूजनं च विधेयकं सर्वपापविनाशाय पावनं च मनोरथं सत्यं शिवं सुन्दरं च नारायणं नमोऽस्तुते व्रतं मे सफलं कुरु सर्वान् कार्यसिद्धये दीनानाथ दयामूर्ते भक्तवत्सल दयानिधे पूर्णिमाव्रतं मे त्वं सदा कुरु सुफलप्रदं नानादोषप्रशमनं सङ्कल्पसिद्धिदायकं सत्यनारायणं देवं नत्वामुच्येत पातकैः गृहशान्तिकरं नित्यं कलत्रसन्ततिप्रदम् आरोग्यं यशसः वृद्धिं सर्वं दत्ते जनार्दनः नरनारीयो सम्यक् पूजये सततं हरिं तेषां न सन्ति विघ्नानि मृत्युप्यपि न दारुणं व्रतेनानेन भक्त्या च यः स्तौति मधुसूदनं प्राप्नोति मोक्षमाशु च आयुरारोग्यमेव च स्तोत्रं सत्यनारायणं पूर्णिमायां पठेन्नरः तस्य सर्वं भवेत् सिद्धं प्रसीदतु जनार्दनः श्रीविष्णुं सत्यनारायणं शुद्धभावं समन्वितं व्रतेन तुष्टवां लोके तं नतोऽहं जनार्दनं पूर्णिमायां यः कुरुते श्रद्धया व्रतमेव च स तुष्यति हृषीकेशः ददाति कामदं फलम् अन्नदानं यथा श्रेष्ठं सत्यनारायणपूजनं कृपां कुरु जगन्नाथ भक्तस्य विघ्ननाशिनं कथाश्रवणसम्पूर्णं पूजनं च विधेयकं सर्वपापविनाशाय पावनं च मनोरथं सत्यं शिवं सुन्दरं च नारायणं नमोऽस्तुते व्रतं मे सफलं कुरु सर्वान् कार्यसिद्धये दीनानाथ दयामूर्ते भक्तवत्सल दयानिधे पूर्णिमाव्रतं मे त्वं सदा कुरु सुफलप्रदं नानादोषप्रशमनं सङ्कल्पसिद्धिदायकं सत्यनारायणं देवं नत्वामुच्येत पातकैः गृहशान्तिकरं नित्यं कलत्रसन्ततिप्रदम् आरोग्यं यशसः वृद्धिं सर्वं दत्ते जनार्दनः नरनारीयो सम्यक् पूजये सततं हरिं तेषां न सन्ति विघ्नानि मृत्युप्यपि न दारुणं व्रतेनानेन भक्त्या च यः स्तौति मधुसूदनं प्राप्नोति मोक्षमाशु च आयुरारोग्यमेव च स्तोत्रं सत्यनारायणं पूर्णिमायां पठेन्नरः तस्य सर्वं भवेत् सिद्धं प्रसीदतु जनार्दनः श्रीविष्णुं सत्यनारायणं शुद्धभावं समन्वितं व्रतेन तुष्टवां लोके तं नतोऽहं जनार्दनं
पूर्णिमायां यः कुरुते श्रद्धया व्रतमेव च स तुष्यति हृषीकेशः ददाति कामदं फलम् अन्नदानं यथा श्रेष्ठं सत्यनारायणपूजनं कृपां कुरु जगन्नाथ भक्तस्य विघ्ननाशिनं कथाश्रवणसम्पूर्णं पूजनं च विधेयकं सर्वपापविनाशाय पावनं च मनोरथं सत्यं शिवं सुन्दरं च नारायणं नमोऽस्तु ते व्रतं मे सफलं कुरु सर्वान् कार्यसिद्धये दीनानाथ दयामूर्ते भक्तवत्सल दयानिधे पूर्णिमाव्रतं मे त्वं सदा कुरु सुफलप्रदं नानादोषप्रशमनं सङ्कल्पसिद्धिदायकं सत्यनारायणं देवं नत्वामुच्येत पातकैः गृहशान्तिकरं नित्यं कलत्रसन्ततिप्रदम् आरोग्यं यशसः वृद्धिं सर्वं दत्ते जनार्दनः नरनारीयो सम्यक् पूजये सततं हरिं तेषां न सन्ति विघ्नानि मृत्युप्यपि न दारुणं व्रतेनानेन भक्त्या च यः स्तौति मधुसूदनं प्राप्नोति मोक्षमाशु च आयुरारोग्यमेव च स्तोत्रं सत्यनारायणं पूर्णिमायां पठेन्नरः तस्य सर्वं भवेत् सिद्धं प्रसीदतु जनार्दनः श्रीविष्णुं सत्यनारायणं शुद्धभावं समन्वितं व्रतेन तुष्टवां लोके तं नतोऽहं जनार्दनं पूर्णिमायां यः कुरुते श्रद्धया व्रतमेव च स तुष्यति हृषीकेशः ददाति कामदं फलम् अन्नदानं यथा श्रेष्ठं सत्यनारायणपूजनं कृपां कुरु जगन्नाथ भक्तस्य विघ्ननाशिनं कथाश्रवणसम्पूर्णं पूजनं च विधेयकं सर्वपापविनाशाय पावनं च मनोरथं सत्यं शिवं सुन्दरं च नारायणं नमोऽस्तु ते व्रतं मे सफलं कुरु सर्वान् कार्यसिद्धये दीनानाथ दयामूर्ते भक्तवत्सल दयानिधे पूर्णिमाव्रतं मे त्वं सदा कुरु सुफलप्रदं नानादोषप्रशमनं सङ्कल्पसिद्धिदायकं सत्यनारायणं देवं नत्वामुच्येत पातकैः गृहशान्तिकरं नित्यं कलत्रसन्ततिप्रदम् आरोग्यं यशसः वृद्धिं सर्वं दत्ते जनार्दनः नरनारीयो सम्यक् पूजये सततं हरिं तेषां न सन्ति विघ्नानि मृत्युप्यपि न दारुणं व्रतेनानेन भक्त्या च यः स्तौति मधुसूदनं प्राप्नोति मोक्षमाशु च आयुरारोग्यमेव च स्तोत्रं सत्यनारायणं पूर्णिमायां पठेन्नरः तस्य सर्वं भवेत् सिद्धं प्रसीदतु जनार्दनः श्रीविष्णुं सत्यनारायणं शुद्धभावं समन्वितं व्रतेन तुष्टवां लोके तं नतोऽहं जनार्दनं पूर्णिमायां यः कुरुते श्रद्धया व्रतमेव च स तुष्यति हृषीकेशः
ददाति कामदं फलम् अन्नदानं यथा श्रेष्ठं सत्यनारायणपूजनं कृपां कुरु जगन्नाथ भक्तस्य विघ्ननाशिनं कथाश्रवणसम्पूर्णं पूजनं च विधेयकं सर्वपापविनाशाय पावनं च मनोरथं सत्यं शिवं सुन्दरं च नारायणं नमोऽस्तु ते व्रतं मे सफलं कुरु सर्वान् कार्यसिद्धये दीनानाथ दयामूर्ते भक्तवत्सल दयानिधे पूर्णिमाव्रतं मे त्वं सदा कुरु सुफलप्रदं नानादोषप्रशमनं सङ्कल्पसिद्धिदायकं सत्यनारायणं देवं नत्वामुच्येत पातकैः गृहशान्तिकरं नित्यं कलत्रसन्ततिप्रदम् आरोग्यं यशसः वृद्धिं सर्वं दत्ते जनार्दनः नरनारीयो सम्यक् पूजये सततं हरिं तेषां न सन्ति विघ्नानि मृत्युप्यपि न दारुणं व्रतेनानेन भक्त्या च यः स्तौति मधुसूदनं प्राप्नोति मोक्षमाशु च आयुरारोग्यमेव च स्तोत्रं सत्यनारायणं पूर्णिमायां पठेन्नरः तस्य सर्वं भवेत् सिद्धं प्रसीदतु जनार्दनः श्रीविष्णुं सत्यनारायणं शुद्धभावं समन्वितं व्रतेन तुष्टवां लोके तं नतोऽहं जनार्दनं पूर्णिमायां यः कुरुते श्रद्धया व्रतमेव च स तुष्यति हृषीकेशः ददाति कामदं फलम् अन्नदानं यथा श्रेष्ठं सत्यनारायणपूजनं कृपां कुरु जगन्नाथ भक्तस्य विघ्ननाशिनं कथाश्रवणसम्पूर्णं पूजनं च विधेयकं सर्वपापविनाशाय पावनं च मनोरथं सत्यं शिवं सुन्दरं च नारायणं नमोऽस्तु ते व्रतं मे सफलं कुरु सर्वान् कार्यसिद्धये दीनानाथ दयामूर्ते भक्तवत्सल दयानिधे पूर्णिमाव्रतं मे त्वं सदा कुरु सुफलप्रदं नानादोषप्रशमनं सङ्कल्पसिद्धिदायकं सत्यनारायणं देवं नत्वामुच्येत पातकैः गृहशान्तिकरं नित्यं कलत्रसन्ततिप्रदम् आरोग्यं यशसः वृद्धिं सर्वं दत्ते जनार्दनः नरनारीयो सम्यक् पूजये सततं हरिं तेषां न सन्ति विघ्नानि मृत्युप्यपि न दारुणं व्रतेनानेन भक्त्या च यः स्तौति मधुसूदनं प्राप्नोति मोक्षमाशु च आयुरारोग्यमेव च स्तोत्रं सत्यनारायणं पूर्णिमायां पठेन्नरः तस्य सर्वं भवेत् सिद्धं प्रसीदतु जनार्दनः श्रीविष्णुं सत्यनारायणं शुद्धभावं समन्वितं व्रतेन तुष्टवां लोके तं नतोऽहं जनार्दनं पूर्णिमायां यः कुरुते श्रद्धया व्रतमेव च स तुष्यति हृषीकेशः ददाति कामदं फलम् अन्नदानं यथा श्रेष्ठं सत्यनारायणपूजनं
कृपां कुरु जगन्नाथ भक्तस्य विघ्ननाशिनं कथाश्रवणसम्पूर्णं पूजनं च विधेयकं सर्वपापविनाशाय पावनं च मनोरथं सत्यं शिवं सुन्दरं च नारायणं नमोऽस्तु ते व्रतं मे सफलं कुरु सर्वान् कार्यसिद्धये दीनानाथ दयामूर्ते भक्तवत्सल दयानिधे पूर्णिमाव्रतं मे त्वं सदा कुरु सुफलप्रदं नानादोषप्रशमनं सङ्कल्पसिद्धिदायकं सत्यनारायणं देवं नत्वामुच्येत पातकैः गृहशान्तिकरं नित्यं कलत्रसन्ततिप्रदम् आरोग्यं यशसः वृद्धिं सर्वं दत्ते जनार्दनः नरनारीयो सम्यक् पूजये सततं हरिं तेषां न सन्ति विघ्नानि मृत्युप्यपि न दारुणं व्रतेनानेन भक्त्या च यः स्तौति मधुसूदनं प्राप्नोति मोक्षमाशु च आयुरारोग्यमेव च स्तोत्रं सत्यनारायणं पूर्णिमायां पठेन्नरः तस्य सर्वं भवेत् सिद्धं प्रसीदतु जनार्दनः श्रीविष्णुं सत्यनारायणं शुद्धभावं समन्वितं व्रतेन तुष्टवां लोके तं नतोऽहं जनार्दनं पूर्णिमायां यः कुरुते श्रद्धया व्रतमेव च स तुष्यति हृषीकेशः ददाति कामदं फलम् अन्नदानं यथा श्रेष्ठं सत्यनारायणपूजनं कृपां कुरु जगन्नाथ भक्तस्य विघ्ननाशिनं कथाश्रवणसम्पूर्णं पूजनं च विधेयकं सर्वपापविनाशाय पावनं च मनोरथं सत्यं शिवं सुन्दरं च नारायणं नमोऽस्तु ते व्रतं मे सफलं कुरु सर्वान् कार्यसिद्धये दीनानाथ दयामूर्ते भक्तवत्सल दयानिधे पूर्णिमाव्रतं मे त्वं सदा कुरु सुफलप्रदं नानादोषप्रशमनं सङ्कल्पसिद्धिदायकं सत्यनारायणं देवं नत्वामुच्येत पातकैः गृहशान्तिकरं नित्यं कलत्रसन्ततिप्रदम् आरोग्यं यशसः वृद्धिं सर्वं दत्ते जनार्दनः नरनारीयो सम्यक् पूजये सततं हरिं तेषां न सन्ति विघ्नानि मृत्युप्यपि न दारुणं व्रतेनानेन भक्त्या च यः स्तौति मधुसूदनं प्राप्नोति मोक्षमाशु च आयुरारोग्यमेव च स्तोत्रं सत्यनारायणं पूर्णिमायां पठेन्नरः तस्य सर्वं भवेत् सिद्धं प्रसीदतु जनार्दनः श्रीविष्णुं सत्यनारायणं शुद्धभावं समन्वितं व्रतेन तुष्टवां लोके तं नतोऽहं जनार्दनं पूर्णिमायां यः कुरुते श्रद्धया व्रतमेव च स तुष्यति हृषीकेशः ददाति कामदं फलम् अन्नदानं यथा श्रेष्ठं सत्यनारायणपूजनं कृपां कुरु जगन्नाथ भक्तस्य विघ्ननाशिनं कथाश्रवणसम्पूर्णं
पूजनं च विधेयकं सर्वपापविनाशाय पावनं च मनोरथं सत्यं शिवं सुन्दरं च नारायणं नमोऽस्तु ते व्रतं मे सफलं कुरु सर्वान् कार्यसिद्धये दीनानाथ दयामूर्ते भक्तवत्सल दयानिधे पूर्णिमाव्रतं मे त्वं सदा कुरु सुफलप्रदं नानादोषप्रशमनं सङ्कल्पसिद्धिदायकं सत्यनारायणं देवं नत्वामुच्येत पातकैः गृहशान्तिकरं नित्यं कलत्रसन्ततिप्रदम् आरोग्यं यशसः वृद्धिं सर्वं दत्ते जनार्दनः नरनारीयो सम्यक् पूजये सततं हरिं तेषां न सन्ति विघ्नानि मृत्युप्यपि न दारुणं व्रतेनानेन भक्त्या च यः स्तौति मधुसूदनं प्राप्नोति मोक्षमाशु च आयुरारोग्यमेव च स्तोत्रं सत्यनारायणं पूर्णिमायां पठेन्नरः तस्य सर्वं भवेत् सिद्धं प्रसीदतु जनार्दनः श्रीसत्यनारायण स्तोत्रं श्रीसत्यनारायणार्पणमस्तु।